अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। अमितशाहः अहमदाबादनगरे सुरेश्वरमहाराजस्य सार्धैकशततमीं जयन्तीमालक्ष्य सार्धैकशतरूप्यकस्य नाणकविशेषस्य कुर्यात् विमोचनम्। गान्धीनगरे सर्वसुविधान्वितस्य क्रीडाकेन्द्रस्य स्थापयेत् आधारशिलाम्। त्रिपुरा राज्ये भाजपा प्रशासनस्य वर्षद्वयपूर्त्यवसरे विशिष्टम् उपवेशनम्। जेपी नड्डाः अथ बीएल सन्तोषः दलस्य महत्वपूर्णे संघटनात्मके उपवेशने कुर्यातां सहभागम्। भारतेन ब्रिटेन देशे समुद्घाटितः स्वीयः चतुर्थः वाणिज्यदूतावासः। विदेशमन्त्री डॉक्टर एस जयशंकरः मैनचेस्टर इत्यत्र कृतवान् दूतावासोद्घाटनम्। असौ उक्तवान् परस्परं सम्पर्क सांस्कृतिक व्यापारिक सम्बन्धाः इतोपि सुदृढाः भवेयुः। इस्राएल देशस्य हमास समूहस्य च मध्ये संघर्षविरामसहमतेः प्रथमचरणं कतिपयदिनेभ्यः पूर्वं समाप्तं जातं, परं द्वितीयचरणस्य सहमतिः साम्प्रतं यावत् न समारब्धा। आईसीसी चैंपियंस ट्रॉफी इत्येतस्याः क्रिकेट प्रतियोगितायाः अन्तिमं निर्णायकचक्रम् अद्य दुबई अन्ताराष्ट्रिय क्रिकेट प्राङ्गणे भवेत् एषा स्पर्धा। भारत न्यूजीलैंड दलयोः निर्णायकद्वन्द्वे स्यात् समेषां दृष्टिः। अथ वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्री अमित शाहः गुजरात राज्यस्य यात्रायामस्ति। असौ अद्य अहमदाबादनगरे आचार्य भगवन्त श्री सागर महाराजस्य सार्धैकशततम्याः जयन्त्याः उपलक्ष्ये 50,000-रूप्यकस्य पणकविशेषस्य विमोचनं कुर्यात्। सहैव अमितशाहः सस्तु साहित्यमुद्रणालयन्यासेन पुनर्मुद्रितानां पुस्तकानां विमोचनं कुर्यात्। गुजरात यात्रावधौ गृहमन्त्री अमितशाहः अहमदाबाद जिला सहकारी बैंक इत्यस्य शतवर्षपूर्तिसमापनमहोत्सवे सहभागं कुर्यात्। तत्रैव असौ गान्धीनगरे गुजरात बार काउन्सिल इत्येतया परिषदा आयोक्ष्यमाणे अधिवक्तॄणां शपथग्रहणसमारोहे अपि सम्मिलितः भवेत्। गान्धीनगरे अमितशाहः हाई परफॉर्मेंस स्पोर्ट्स सेंटर इत्यस्य क्रीडाकेन्द्रस्य शिलान्यासम् अपि कुर्यात्। असौ गान्धीनगरे एव अस्य वर्षस्य शाश्वत मिथिला महोत्सवे अपि सहभागं कुर्यात्। प्रधानमंत्री नरेंद्र मोदी मार्च मासस्य 11 दिनाङ्के 12 च दिनाङ्के मॉरिशस देशस्य यात्रायां भविष्यति। प्रधानमंत्री मोदी मॉरिशस देशस्य राष्ट्रीय दिवस समारोहे मुख्यातिथित्वेन सहभागं करिष्यति। एतस्मिन् समारोहे भारतीय नौसेनायाः एकपोतेन सह भारतीय रक्षाबलानाम् एकः समूहः अपि सहभागं करिष्यति। प्रधानमंत्री मॉरिशस देशस्य राष्ट्रपतिना सह तत्र मेलनं करिष्यति। सहैव प्रधानमंत्री मॉरिशस देशस्य प्रधानमन्त्रिणा अथ अन्य गणमान्यजनैः सह महत्वपूर्णानि द्विपक्षीयोपवेशनानि समाचरिष्यति। ध्येयं यत् प्रधानमंत्री 15,200 वर्षे मॉरिशस देशस्य यात्रां कृतवान् इति संसूचितवान् विदेशसचिवः मिस्त्रीवर्यः। अन्ताराष्ट्रीय महिला दिवसस्य अवसरे प्रधानमंत्री नरेंद्र मोदी गुजरात राज्यस्य नवसारी इत्यत्र लखपति दीदी इत्येताभिः भगिनीभिः सह मेलनम् अकरोत्। प्रधानमंत्री महिलाभिः सह तासाम् अनुभवेषु चर्चाम् अकरोत्। प्रधानमन्त्रिणः विभिन्नाः योजनाः कथम् एतासां महिलानां जीवने परिवर्तनम् आनयन्ति अथ आर्थिकरूपेण प्राबल्यं च कथं प्रददति इति विषयमालक्ष्य स्वविचारान् अपि महिलाः तत्र प्रकटितवत्यः। एतस्मिन् अवसरे प्रधानमंत्री उक्तवान् यत् ऋणहरणक्रमे प्रशासनं स्वयं सहायता समूहानां सामर्थ्यं 5 गुणितं कृतवत्। फलतः 20 लाख रूप्यकाणां ऋणं प्रत्याभूतिं विना एव तत्र प्रदीयमानमस्ति। जब हमारी एक बहन लखपति दीदी बनती है तो पूरे परिवार का भाग्य बदल जाता है। महिलाएं अपने काम में गांव की दूसरी महिलाओं को भी जोड़ती है और मेरा तो विश्वास है जिस काम को माताएं बहनें हाथ लगाती है ना, उस काम का गर्व भी बढ़ जाता है।
धीरे धीरे घर से शुरू हुआ काम एक आर्थिक आंदोलन बन जाता है। सेल्फ हेल्प ग्रुप के इसी सामर्थ्य को निखारने के लिए बीते 10 वर्षों में हमारी सरकार ने इसके बजट को 5 गुना बढ़ा दिया। इन स्वयं सहायता समूहों को 20 लाख रुपए तक का बिना गारंटी का लोन दिया जा रहा है। प्रधानमंत्री नवसारी इत्यत्र एव लखपति दीदी सम्मेलने सहभागं कृतवान्। तत्र लखपति दीदी इत्येतासां भगिनीनाम् असौ सम्माननं कृतवान्। सहैव उत्कृष्टकार्यार्थं ताभ्यः प्रमाणपत्राणि अपि प्रदत्तवान्। प्रधानमन्त्रिणा उक्तं यत् विगतदशकं महिलानां दृढीकरणस्य नेतृत्वस्य च अवर्तत। एतस्यां स्थित्यां विकसितभारतस्य लक्ष्यं पूर्णं कर्तुं महिलानां प्रबला भूमिका भविष्यति इति। प्रधानमंत्री ग्रामीणार्थव्यवस्थां समृद्धां कर्तुं गुजरात प्रशासनस्य जी सफल जी मैत्री इत्येतयोः योजनयोः शुभारम्भं कृतवान्। ध्येयमिदं यत् जी सफल इत्येषा योजना अन्त्योदयपत्रधारकाणां दृढीकरणाय समारब्धा अस्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या विकसित भारते महिलानां भूमिकां विशिष्टां ख्यापितवती। ह्यः नवदिल्ल्याः विज्ञानभवने अन्ताराष्ट्रिय महिला दिवसावसरे नारी शक्ति द्वारा विकसित भारतम् इति विषयाधृतं राष्ट्रिय सम्मेलनम् असौ उद्घाटितवती। राष्ट्रपतिवर्या तत्र उक्तवती यत् राजनीतिकार्थिक सामाजिक क्षेत्रेषु नार्यः शक्तिमतीः कर्तुं भारतप्रशासनं निरन्तरं प्रयासरतम् अस्ति। अंतर्राष्ट्रीय महिला दिवसावसरे दिल्लीवासिभ्यः महिलाभ्यः मुख्यमंत्रिपदासीनया महत् उपायनं प्रदत्तम्। दिल्ली प्रशासनस्य मन्त्रिमण्डलेन शनिवासरे महिला समृद्धि योजनायाः अनुमोदनं कृतम्। एतस्याः योजनायाः अन्तर्गतम् अधुना महिलाः प्रतिमासं 2,200 सम्मानराशिं प्राप्नुयुः। ऐषमः एतस्यै योजनायै 100,500 कोटिरूप्यकाणाम् आवण्टनं कृतमस्ति। अवधेयं यत् महिला समृद्धि योजनायाः लाभाः आरम्भक्रमे केवलं बीपीएल इति निम्ननिर्धनतारेखापत्रकवतीभ्यः महिलाभ्यः एव प्रदास्यते। दिल्ली प्रशासनं वर्तमाने एकं जालपुटं निर्माति येन योजनायै एतस्यै पञ्जीकरणं सम्भवेत्। चेन्नई नगरस्थितायाम् ओटीए अर्थात् अधिकारी प्रशिक्षणाकादम्याम् आयोजिते पासिंग आउट परेड इत्येतस्मिन् पथ सञ्चलने 24 संख्याकाः महिलाः समेत्य शताधिकाः सैन्याधिकारिणः भारतीयसेनायां नियुक्तिं प्राप्नुवन्। एताः युवमहिला सैन्याधिकारिण्यः साम्प्रतं भारतीयसेनायाः अभिन्नाङ्गत्वेन सन्ति। ताः एतत् ऐतिहासिकं दिनं सर्वाभ्यः महिलाभ्यः समर्प्य स्वकम् उत्साहं प्रदर्शितवत्यः। I think it's a very big feat, first of all, that this academy is the first academy that has accepted women cadets since quite a long time now. And the 24 of us passing today, I would say, have formed a very special and close bond. And to pass out together as a course is something we all will remember. The hardships that we went through, the happy times that we went through, all of us will stick with us throughout. भारतेन ब्रिटेन देशे समुद्घाटितः स्वीयः चतुर्थः वाणिज्यदूतावासः। विदेशमन्त्री डॉक्टर एस जयशंकरः तत्र मैनचेस्टर इत्यत्र दूतावासस्य उद्घाटनं कृतवान्। असौ तत्र उक्तवान् यत् अनेन परस्परं सम्पर्क सांस्कृतिक व्यापारिक सम्बन्धाः इतोपि दृढाः भविष्यन्ति इति। इस्राएल देशस्य हमास समूहस्य च मध्ये संघर्षविरामसहमतेः प्रथमचरणं कतिपयदिनेभ्यः पूर्वं समाप्तं जातं। परं द्वितीयचरणस्य सहमतिः साम्प्रतं यावत् न समारब्धा अस्ति। गाजा क्षेत्रात् बन्धकानां मुक्तीकरणमालक्ष्य इस्राएल देशस्य नागरिकाः उक्तवन्तः यत् संघर्षविरामसहमतेः द्वितीयचरणं यदि न आरप्स्यते तर्हि संघर्षः तु पुनः भविष्यति।
दिल्ली विश्वविद्यालयस्य संस्कृत विभागः भारतीय दार्शनिकानुसंधान परिषदः संयुक्त तत्त्वावधाने व्याकरणदर्शनस्य सुप्रतिष्ठितस्य भर्तृहरिविरचितस्य वाक्यपदीय ग्रन्थस्य पदकाण्डमाश्रित्य 10 दिवसीयायाः राष्ट्रियकार्यशालायाः आयोजनं करोति। एतस्यां हि कार्यशालायां समग्रदेशतः विद्वांसः, प्राध्यापकाः, शोधार्थिनः च प्रतिभागिरूपेण उपस्थिताः सन्ति। कार्यशालायाः उद्घाटनसत्रमेतत् दिल्ली विश्वविद्यालयस्य महर्षिकर्णाद भवने समायोजितं गतं। तत्र च मुख्यवक्तृत्वेन समुपस्थितः मुम्बईस्थितायाः IIT इति संस्थायाः संस्कृताचार्यः प्रोफेसर मल्हार कुलकर्णिवर्यः वाक्यपदीयग्रन्थस्य महत्तां ख्यापयन् एतस्य अध्ययनार्थं युवच्छात्रान् अध्यर्थितवान्। को नाम शब्दः, कश्च अर्थः इति यदि ज्ञातव्यं तर्हि तदर्थम् अयमत्यन्तं महान् ग्रन्थः अस्माकं सविधे उपलब्धो वर्तते इति अस्माकम् अत्यन्तम् उपकारः। वाक्यपदीयं, वाक्यपदीये शब्दस्य अर्थस्य च यः सम्बन्धः तत्र अत्यन्तं मूलभूतं चिन्तनं दरीदृश्यते। ये तावत् ग्रन्थम् एतं पठन्ति तेषां बुद्ध्यैक्यम् अवश्यं भवति इति अनुभवः। एवञ्च अवश्यं छात्रैः सर्वैरेव अयं ग्रन्थः पठनीयः इति मम अभ्यर्थना। दिल्ली विश्वविद्यालयस्य कलासंकायस्य अधिष्ठातारं समेत्य अन्ये विभागीयाः आचार्याः तत्र कार्यक्रमे समवेताः आसन्। राष्ट्रव्यापिन्याः कार्यशालायाः उद्घाटनसत्रे उपस्थितौ दिल्ली विश्वविद्यालयस्य संस्कृतविभागस्य भूतपूर्वाध्यक्षः किञ्च वर्तमानाध्यक्षः स्वीयं कथ्यम् आयोजनस्य उपयोगितां च उपस्थापितवन्तौ। यूनिटी ऑफ सेंटेंस कैसे हो ये भर्तृहरि बतलाते हैं हमको। आज लैंग्वेज फिलॉसफी सब जगह पढ़ी जा रही है, पूरे विश्व भर में पढ़ी जा रही है और इसलिए वाक्यपदीय बहुत महत्वपूर्ण ग्रंथ है। वाक्यपदीयं भर्तृहरि विरचितं संस्कृत भाषायां निबद्धम् एकं व्याकरणदर्शनम् अस्ति यस्य सम्बन्धः केवलं संस्कृतभाषया नास्ति परं भाषया अस्ति। भाषा सामान्यस्य सिद्धान्तान् इदं ग्रन्थरत्नं प्रतिपादयति। न केवलं भाषा अध्येतॄणां कृते, मनोवैज्ञानिकानां कृते, दर्शनशास्त्र अध्येतॄणां कृते, कॉग्निटिव लिंग्विस्टिक्स इत्यस्य नूतनस्य कस्यचन शास्त्रस्य अध्येतॄणां कृते अयं विषयः अतितरां महत्त्वं भजमानः वर्तते। तस्मात् संस्कृतविभागेन एतत् तत्त्वं बारम्बारम् अनुभूतं यत् अस्य ग्रन्थस्य अध्ययनं संस्कृतस्य छात्राः, अन्ये च छात्राः नितरां कुर्युः इत्येतत् सर्वं तत्त्वं मनसि निधाय अस्माभिः इयं कार्यशाला प्रार्थिता वर्तते। सा च प्रार्थिता प्रार्थना भारतसर्वकारेण स्वीकृता अत्र प्रचाल्यमाना वर्तते। ICC चैम्पियंस ट्रॉफी इत्येतस्याः क्रिकेट प्रतियोगितायाः अन्तिमं निर्णायकचक्रम् अद्य भवेत्। दुबई अन्ताराष्ट्रिय क्रिकेट प्राङ्गणे एषा स्पर्धा भवेत्। भारत न्यूजीलैंड दलयोः निर्णायकद्वन्द्वे समेषामपि दृष्टिः स्यात्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।